नतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम् अव्ययभाव प्रकरणम् अस्माभिः समाप्तं। ततः अनन्तरं तत्पुरुष समास विषय अधुना पश्यामः। किन्तु गतकक्षायाम् अस्माभिः रेकार्ड् न कृतमासीत् इति कृत्वा किञ्चित् अन्तिमानि सूत्राणि पुनः एकवारम् अहं वदामि। अनश्च इति एकं सूत्रं दृष्टमासीत्। अनश्च अस्य अर्थः कः? अन्नन्तात् नाम यस्य शब्दस्य अन्तः अन् इति शब्देन भवति। उदाहरणं राजन्, आत्मन्। तस्मात् किं भवति? टच् प्रत्ययः कर्तव्यः भवति। टच् प्रत्ययस्य आकारः अवशिष्यते। तत् रूपाणि कीदृशानि भवन्ति? राजन् इति अन्नन्त, ततः षष्ठीविभक्तेः प्रत्ययः ङस् इति, उप इति अव्ययं समीपार्थक। राज्ञः समीपे इत्यस्य समस्तपदं किं भविष्यति? उपराज। उपराजम् इति करणीयम्। कथं भवति? उपसर्जनं प्राक् प्रयोजम् इति कृत्वा उप इति अव्ययं पूर्वं स्थापितं। राजन् ङस् इति स्थितिः। ङस् प्रत्ययस्य लोपः भवति, अवशिष्यते उपराजन्। अधुना नकारस्य लोपः प्राप्नोति। तस्मात् प्राक् अत्र अनेन सूत्रेण अनश्च इत्यनेन सूत्रेण टच् प्रत्ययः कर्तव्यः। उपराजन् प्लस् ट अकारः अवशिष्यते। चुटु इत्यनेन टकारस्य लोपः भवति। चकारस्य लोपः हलन्त्यम् इत्यनेन तस्य ईत् संज्ञा, तस्य लोपः इत्यनेन लोपः, अवशिष्यते अकार एव। उपराजन् अ इति स्थितिः। तत्र नकारस्य लोपः प्राप्नोति, अल्लोपो नः इति सूत्रेण। तत् प्राप्ते सति अग्रिमम् एकं सूत्रमस्ति नस्तद्धिते। न अन्तस्य नाम नान्तस्य। नान्तस्य भस्यटेः लोपः स्यात्। टी भागस्य लोपः भवति इति इदं सूत्रं वदति। टी भागः कः? अन् इति टी भागः वर्तते। तस्य टी भागस्य अनेन सूत्रेण लोपः भवति। कदा? निमित्तं किं? तद्धिते। तद्धिते परे सति लोपः कृतः। उपराज् अन् इति भागस्य लोपः जातः, अकार अवशिष्यते। अयम् अकारः जकार मध्ये गच्छति, उपराज इति अवशिष्यते। ततः अव्ययीभावश्च पुनः स्वादि उत्पत्तिः भवति, नपुंसकत्वं भवति। अव्ययात् आप्सुपः प्राप्नोति, किन्तु अदन्तत्वात् तत्र नाव्ययीभावात् अतोऽन्त्वपञ्चम्याः अनेन पञ्चमीं विना अमादेशः भवति सर्वत्र। चेत् उपराज अम् इति स्थितिः। अमि पूर्वम् इत्यनेन पूर्वरूपम् उपराजम् इति तत्र रूपम्। नपुंसकात् अन्यतरस्याम् अत्रापि अन्नन्त एव शब्दः, किन्तु क्लीबं नाम अत्र नपुंसकत्वं। नपुंसक यदि अन्नन्त शब्दः वर्तते तदन्तात् अपि शब्दात् किं भवति? टच् प्रत्ययः भवति, किन्तु विकल्पेन भवति। विकल्पेन क्रियते चेत् रूपद्वयं। कथं भवति? प्रक्रिया समाना एव अस्ति। उपचर्मम् इति एकस्मिन् पक्षे तस्य टच् प्रत्यये इदं रूपं। यत्र टच् प्रत्ययस्य अभावः वर्तते तत्र कीदृशम्? उपचर्मन् प्लस् सु इति स्थितिः। तत्र अव्ययात् आप्सुपः अनेन आप्सुपः सुलोपः भवति, अवशिष्यते उपचर्मन्। तत्र नकारस्य अपि लोपः भवति। न लोप प्रातिपदिकान्तस्य, अवशिष्यते उपचर्म। तत्र टच् प्रत्ययः न भवति, विकल्पेन अस्ति इति कृत्वा। झयः इति अन्तिमं सूत्रमासीत्। झयन्तात् अव्ययीभावात् टच् विकल्पेन भवति। यदि अन्ते झय प्रत्याहारस्थ कश्चन वर्णः वर्तते, समिद्, झवय, घडधश्, जबगडदश्, खपचटत चटतौ, कपय इत्यादिकम् इत्यादिषु सर्वेषु ध द इत्यादिकं भवति। झयन्तात् अव्ययीभावात् टच् प्रत्यय विकल्पेन भवति। अत्रापि प्रक्रिया समानमेव। उपसमिधम् अपरस्मिन् पक्षे तत्र टच् प्रत्ययः न भवति, तदा उपसमित्
अथवा उपसमिद् इति विकल्पेन रूपद्वयम् इति अव्ययभावप्रकरणम् अत्र समाप्तमासीत्। दिनं दिनं प्रति प्रतिदिनं चक्रेण युगपत् सचक्रं ब्राह्मणानां समृद्धिः सुब्राह्मणं क्षत्राणां सम्पत्तिः सक्षत्रं गुरोः पश्चात् अनुगुरु त्रयाणां यमुनानां समाहारः त्रियमुनं ज्येष्ठस्यानुपूर्वेण अनुज्येष्ठम् इत्यादिकं सर्वम् अस्माभिः साधितमेव। अतिहिमम् अस्य किम् आसीत्? शीघ्रं शीघ्रं वदन्तु, ततः अग्रे सरामः। अतिहिमं हिमस्य श्रोतुं न पारयामि। अच्छा, म्यूट् सन्ति सर्वे। अतिहिमं हिमस्य अत्ययः अतिहिमं ससमासम् अधीते नाम किं? समास ग्रंथ प्रकरण पर्यन्तम् अधीते इत्यादिकम्। अधिविष्णु विष्णु विषये विष्णु मध्ये उपगिरं गिरेः समीपम् अधिजरसं जरायाम् इति अर्थः। जरायां प्रतिदिनं दिनं दिनं प्रति प्रत्येकम् एकमेकं प्रति। अधुना अग्रिमं प्रकरणम् अस्ति तत्पुरुष समास प्रकरणम्। अद्य केवल तत्पुरुषस्य मुख्य कार्यम् अथवा मुख्य सूत्रं किं किम् अस्ति तत् पश्यामः। तदनन्तरं सूत्रैकशः पश्यामः, एकैकं सूत्रं पश्यामः। अहम् अद्य केवलं परिचयं कारयामि तत्पुरुषः किम्। अत्र मुख्यम् इदं वाक्यम् अस्माभिः ज्ञातमेव। प्रायेण उत्तरपदार्थप्रधानः तत्पुरुषः। उत्तरपदं यद्भवति तस्य अर्थस्य यदि प्रधानता अस्ति चेत् सः समासः तत्पुरुषः समासः। उत्तरपदस्य अर्थः यदि क्रियया अन्वितो भवति तर्हि सः तत्पुरुषः इत्यर्थः। उदाहरणं किं? राष्ट्रध्वजः इति उदाहरणं। राष्ट्रध्वजः, राष्ट्रध्वजं नमस्कुरु। अस्मिन् वाक्ये उत्तरपदमस्ति ध्वजम्। एक मिनिट। तत्पुरुषः राष्ट्रध्वजं नमस्कुरु इत्यत्र ध्वजं नमस्कुरु यदा वदामः ध्वज इति पदं क्रियया अन्वेति इति कृत्वा अत्र उत्तरपदस्य प्रधानता वर्तते। राष्ट्रध्वजं नमस्कुरु यदा वदामः तदा वयं ध्वजं नमस्कुर्मः। यद्यपि ध्वजं राष्ट्रस्य प्रतीकम् अस्ति किन्तु वयं नमस्कारं ध्वजं प्रति कुर्मः खलु इति कृत्वा उत्तरपदस्य तत्र प्रधानता वर्तते। अधुना किं भवति अस्मिन् समासे? प्रथमा द्वितीया तृतीया चतुर्थी पंचमी षष्ठी सप्तमी इत्यादयः विभक्तयः सन्ति, इत्यादि विभक्ति सन्ति खलु। अधुना यस्य विभक्तेः लोपः तस्य एव नामः समासस्य कृते दीयते। यदि द्वितीया विभक्तेः लोपः जातः चेत् द्वितीया तत्पुरुष समासः। यदि षष्ठी विभक्तेः लोपः जातः चेत् षष्ठी तत्पुरुषः समासः। तादृशं सर्वत्र अधुना भविष्यति। अग्रे प्रथमा विषये वयम् अन्ततो गत्वा पश्यामः, किन्तु मुख्यं किं? द्वितीया तृतीया चतुर्थी पंचमी षष्ठी तथा सप्तमी एताः विभक्तयः मुख्याः। द्वितीया तत्पुरुष इत्यस्य एकम् उदाहरणं वदामि। गृहम् इति द्वितीया विभक्ति एकवचनं। गृहं गतः, सः गृहं गतः। गृहम् इत्यत्र द्वितीया विभक्तेः अम् प्रत्ययः वर्तते, तस्य लोपः भवति यदा समस्तपदं कुर्मः, गृहगत इति अवशिष्यते। तथैव नखैः भिन्नः, नखैः इति तृतीयान्तं पदं, तस्य लोपः भविष्यति तृतीयान्तम् इत्यस्य, अवशिष्यते नख प्लस भिन्न, नख भिन्नः। तृतीया तत्पुरुष समास। चतुर्थी तत्पुरुष मध्ये किं भवति? गवे इति चतुर्थी विभक्ति। तत्र गौ इति शब्दस्य चतुर्थी विभक्तेः लोपः भवति, अवशिष्यते गो।
हितं, गोहितं, तथैव चोरात् भयं चोरभयं, वृक्षस्य मूलं वृक्षमूलम्, अथवा राज्ञः पुरुषः राजपुरुषः, कार्ये कुशलः कार्यकुशलः। यस्याः विभक्तेः लोपः तस्य नाम दीयते। एतत्तु सामान्यप्रकारः तत्पुरुषसमासस्य। अधुना एकैकं सूत्रं पूर्वमेव अहं बोधयामि, नाम मुख्यानि सूत्राणि अधुना अत्र स्थापयामि, ततः प्रकरण वाइज वयं लघुसिद्धान्तमध्ये यथा दत्तमस्ति तथा गच्छामः अनन्तरम्। अद्य केवलम् एवमेव अहं प्रतिपादयामि। द्वितीया तत्पुरुषसमासः, तस्य सूत्रमस्ति द्वितीयाश्रितातीतपतितगतात्यस्तप्राप्तापन्नैः। द्वितीया तत्पुरुषसमासः भवति यदा उत्तरपदे एते शब्दाः सन्ति, एतेषु कश्चन शब्दः अस्ति चेत् सः द्वितीया तत्पुरुषसमासः। श्रितः इत्यस्य अर्थः आश्रितः, श्रितः, रिसोर्टेड टू इति अर्थः। अतीतः मीन्स वन हु हैज गॉन, अतीतः or whatever is gone. पतितः one who has fallen down or पतितः fallen. गतः इत्यस्य gone इति अर्थः। अत्यस्तः, अत्यस्तः इत्यस्य पुनः अस्माभिः शब्दः दृष्टः अव्ययीभावसमासे, नाशः अथवा पास्ट अथवा कास्ट बियॉन्ड इत्यपि अर्थः। प्राप्तः, प्राप्तः reached, attained, that way. Apannah also means possessed. So these are some examples. So whenever you find any of these pada in sentence or any word, that would be known as dvitiya tatpurusha samasa. So while splitting that samasta pada, you have to add dvitiya vibhakti. Krishna shritah, it would be krishnam shritah. कृष्णं श्रितः इति तत्र द्वितीया तत्पुरुष समासः। दुःखम् अतीतः दुःखातीतः, इतोपि किमपि उदाहरणम् अस्य कर्तुं शक्यते वा? श्रित, पतित, अतीत इत्यादिकानां। द्वन्द्वातीत। हाँ, द्वन्द्वातीतः नाम द्वन्द्वं शीतोष्णं, शीतोष्णं दुःखम इत्यादिकं यद्वन्द्वं पेयर तद अतीतं येन, अथवा वन हु हैज पास दैट, गॉन दैट बियॉन्ड द दुःखम और द्वंद्व। अतीतः इज मुख्यम हियर, वन अतीत दुःखम अतीतः दुःखातीतः। नेक्स्ट कूप पतितः, अस्य अर्थः कूपम पतितः, वन हु हैज फॉलन डाउन इनटू वेल। इतोपि किमपि कर्तुं शक्यते वा? पतितः I can say bhumim patitah. भूमिं पतितः, समस्तपदं भूमिपतितः। भूमिपतितः, भूपतितः। समीचीनम्। अग्रिमं ग्रामगतः, ग्रामं गतः, ग्रामगतः। इतोपि उदाहरणं। विद्या, विद्यालयं, हाँ, विद्यालयगतः, देशगतः, नगरगतः इत्यादिकं सर्वं। नगरं गतः, नगरगतः, देशं गतः, देशगतः, स्वर्गं गतः, स्वर्गगतः इत्यादिकं। मार्गात्यस्तः, बियॉन्ड, गोइंग बियॉन्ड, अत्यस्तः, मार्गम अत्यस्तः। प्राप्तः, भयं प्राप्तः, भय प्राप्तः। मोक्षं प्राप्तः, मोक्ष प्राप्तः। इतोपि धनं प्राप्तः, धन प्राप्तः। आपन्नः, संशयः, संशयम् आपन्नः,
संशयापन्नः, संशयम् आपन्नः संशयापन्नः, शङ्काम् आपन्नः, दुःखम् आपन्नः दुःखापन्नः, कापन्नः, सुखम् आपन्नः सुखापन्नः इत्यादिकं सर्वम् अयमेव द्वितीया तत्पुरुष समासः। द्वितीयामध्ये एवमेव वर्तते। तृतीयार्थे सूत्रं वर्तते पूर्वसदृश सम ऊनार्थ कलह निपुण मिश्रश्लक्ष्णैः इति एकं सूत्रं भविष्यति। लघुसिद्धान्तकौमुद्याम् इतोपि सन्ति सूत्राणि, किन्तु इदं यदि स्मर्यते तदपि सफिशियेंट वर्तते, अलं वर्तते। पूर्वम् इत्यस्य बिफोर इति अर्थः भवति। यदा समासः भवति मासपूर्वः इति समासः, विग्रहसमये कथं भवति? मासेन पूर्वः, मासपूर्वः, वन हू हैज बोर्न मासपूर्वः, बिफोर 1 month, मासपूर्वः, मासेन पूर्वः मासपूर्वः। सदृशः, सदृशः सिमिलर। मातृसदृशः विग्रहं कथं भविष्यति अस्य? मात्रेण सदृशः, मातृ इति ऋकारान्त शब्द, ऋकारान्त विभक्ति भवति। मात्रा, मात्रा सदृश, हाँ, मात्रा सदृशः, जननी सदृशः, जनन्या सदृशः। इतोपि समः, भगिन्या सदृश, हाँ, भगिन्या सदृशः, भगिनी सदृशः, हाँ, बंधु सदृशः, बंधुने, सॉरी, बंधुना सदृशः, बंधु सदृशः, गुरुणा सदृशः, गुरु सदृशः। तथैव समः तुल्य इति अपि शब्दः उपयोक्तुं शक्यते सदृशार्थक। सम, मात्रा सम, मातृसम, मातृसमा वस्तुतः स्त्रीलिंगे यदि कर्तव्यं चेत् मातृसमा, मातृतुल्या इति कर्तुं शक्यते। पितृसमः, पितृ, बन्धुसमः, बन्धुतुल्य, पितृतुल्य इति कर्तुं शक्यते। ऊनार्थकः अपि ऊन इति शब्दः प्रयुज्यते। एकेन ऊनः, एकोन, एकोन विंशतिः यदा वदामः तदा तस्य अर्थः किं? विंशति, किन्तु केन ऊनम्? एकेन ऊनं विंशतिः, एकोनविंशति, 29, 39, तदेव एकेन ऊनम् एकोनम्। पादेन ऊनं पादोनं, पादोन अष्टवादनं नववादनम् इति वदामः खलु, पादेन ऊनं पादोनम् इति। ठीक है, अगला शब्द कलह। कलह इत्यस्मिन् अर्थे अपि समासः भवति, तृतीया तत्पुरुष समासः। वाक्कलह यदि वदामः तस्य विभक्ति नाम विग्रह कथं? वाक् इति शब्दः, वाक् वाचौ वाचः, वाचं वाचौ वाचः, वाचा, वाचाकलहः वाक्कलहः इति वदामः। वाण्याकलहः वाणीकलहः। इतोपि केन केन कलहः भवति? वाण्या एव भवति कलहः, इतोपि किमपि भवति वा? निपुणः, एक्सपर्ट। आचारेण निपुणः, आचार निपुणः। आचारेण निपुणः, आचार निपुणः। इतोपि किमपि वक्तुं शक्यते। मिश्रः, मिक्स्ड। श्लक्ष्णः, टेंडर। बाणेन हतः, बाणहतः। यद्यपि हतः इति शब्दः दत्तः न, किन्तु कर्तुं शक्यते। तप्रत्ययान्त शब्दयोगे तत्र बाणेन हतः, बाणहतः इत्यादिकं कर्तुं शक्यते। नख, नखे, नखैः भिन्नः, नखभिन्नः। नखैः निर्भिन्नः इत्यपि भवति। विद्या, what is nakhaihi bhinnaha mean? one who is teared apart, tore apart by nails. Yes, Hiranyakashipu, etc. Nakai, or apple, etc. Or what? Mango. Ratnagiri mango. Alphonse. Nakaihi bhinnaha, nakhavinnaha.
नखभिन्नम् आम्रफलम् इति। विद्याहीनः इत्यस्य विग्रहः विद्यया हीनः, विद्याहीनः। विद्याविहीनः पशु, सुभाषितं वर्तते एकम्। विद्याविहीनः, विहीनः अपि विहीनः विहीनः शब्दैः योगे तृतीया तत्पुरुषः भवति। विद्यया हीनः विद्याहीन, ज्ञानेन हीनः ज्ञानहीनः, अथवा शून्यः, हीन इत्यस्मिन् अर्थे शून्यः इत्यपि कर्तुं शक्यते। चतुर्थी तत्पुरुष समास। तत्र सूत्रमस्ति चतुर्थी तदर्थार्थ बलिहित सुख रक्षितैः इति सूत्रम्। यदि उत्तरपदे अर्थ तदर्थ नाम प्रकृति विकृति यदि तदा भवति तदा तदर्थ इति उपयुज्यते। अर्थ फॉर समथिंग, बलि ऑफरिंग्स, हित वेलफेयर, सुख pleasure, rakshitam protected, save, etc. With these meanings, if these padas are in uttar pada, that will be known as chaturthi tatpurusha samasa. So let's see the example. Kundala hiranyam, kundala hiranyam, kundalaya hiranyam iti kundala hiranyam. Hiranyam nama suvarnam. Suvarnam for what? Kundalaya इति कृत्वा कुंडलाय। तत्र प्रकृति विकृति भवति सर्वदा। तदर्थ नाम तस्य तस्मै इदम इति कर्तव्यम। तदर्थ नाम फॉर दैट, देयरफॉर ऐसा नहीं होगा, ये गलत लिखा है, फॉर, अरे देयरफॉर आल्सो इट कैन हैपन, राइट। ओके, वो दोनों रखता हूँ। देयरफॉर, देयरफॉर मतलब उसके लिए, ऐसा अर्थ होता है कि देयरफॉर का? नहीं ना? हाँ जी, होता है। अच्छा, देयरफॉर, फॉर दैट, इस अर्थ में। तो कुंडलाय हिरण्यम, कुंडल हिरण्यम। युपाय दारु, युपाय दारु, दारु इति शब्दस्य अर्थः भवति काष्ठम। युपाय यज्ञाय, यज्ञस्तंभः यः भवति तत्स्तंभ निमित्त्यर्थं दारु नाम इदं काष्ठं। युपाय दारु, युपदारु। बलि, what does yupa mean? yupa means that yajna stambha, where actually those pashu अच्छा, to be, you know, they used to be tied, बांधे जाते थे। हमने रघुवंश में देखे ना, जब दिलीप राजा राइट, आश्रम में प्रवेश कर रहे थे तब किसी गांव में उन्होंने विजिट किया और वो स्तंभ देख रहे थे, वो इनके द्वारा ही प्रदान किए गए थे। चलो, युपदारु। भूत बलि, भूताय बलि, भूत बलि, बलि इत्यस्य ओदनम इत्यादिकम, अन्नपिंडः इति अर्थः। भूतेभ्यः बलिः भूत बलिः, अथवा भूताय बलिः सिंगुलर अपि शक्यते, भूत बलिः। हित इति शब्दस्य योगे अपि तत्र चतुर्थी तत्पुरुषः भवति। गवे हितं गोहितं, गवे हितं गोहितं, तथा अन्यदपि कर्तुं शक्यते। कुर्वन्तु हितम् इति शब्दस्य प्रयोगं कृत्वा। कस्मै हितं? जनहितम्। जनहितं, जनाय हितम् अथवा जनेभ्यः हितं, जनहितं। अस्तु, तद्वदेव गोसुखं, गवे सुखं गोसुखं। रक्षितं, गवे रक्षितं, फॉर काउ इट इज प्रोटेक्टेड, इट माइट बी तृणम एक्सेट्रा। सो गवे रक्षितं गो रक्षितं, अथवा क्षेत्रम इत्यादिकम अपि भवति। गो रक्षितं नाम किं? गवे, फॉर काउ इट इज प्रोटेक्टेड। द्विजाय अयं सुपः, सुपः नाम अन्न पदार्थः, सुप विशेषः, दाल वगैरह हम बोलते हैं ना उसको। शिशवे इदं शिश्वर्थम, छात्राय इदं अथवा इयं यवागुः, छात्रार्थ यवागुः इति वदामः। यवागु नाम तत्र ये एक खाने का पदार्थ है
जो गेहूं से उसके टुकड़े करते हैं शायद, और उससे खीर जैसा कुछ बनाते हैं। उत्तर में बहुत चलता है वो, दिल्ली में वगैरह। उसमें पायस वगैरह डालते हैं और वो पकाते हैं, उसको यवागु बोलते हैं। किस चीज में? सॉरी, किस चीज को? गेहूं के एकदम बारीक बारीक टुकड़े करते हैं वो, अच्छा अच्छा, हाँ जी। उसको दूध के साथ शायद पकाते हैं, या यवागु। I have a question हम्म in the previous. हम्म You said artha, right? हम्म Yupadaru. But that artha didn't come as a word in that Samasapada. मीन्स फॉर, ना अर्थपद एक्चुअली अर्थ द्विज योपार्थ इति कर्तुं शक्यते। पर्पज। हाँ, अत्र पर्पज। I have given the example. Let me put there. Sorry. I think the word meaning was incorrect. It meant purpose. Artha means Purpose. purpose. Okay. जी, तो ये वाला शब्द यहाँ यूज कर लेते। द्विजार्थः, द्विजार्थम अथवा द्विजार्था। तो अगला वाला शब्द यदि सुप आप पुल्लिंग वाला शब्द यूज कर रहे हैं तो द्विजार्थः। नपुंसक लिंग यदि दुग्धम इत्यादिकं किमपि उपयोक्तुम् इच्छन्ति चेत् द्विजार्थम अथवा द्विजार्था ब्राह्मणस्य कृते इति अर्थः। So when we say Japamala, is that Chaturthi samasa? जपायमाला, हाँ। अच्छा, okay. Thank you. अथवा जपस्य माला नाम तत्र पुनः द्विधा अपि कर्तुं शक्यं। षष्ठी जपस्य माला, जपमाला, जपायमाला, जपमाला। समासः तु अर्थ इत्यस्मिन् अर्थे यदि भवति प्रयुज्यते तदा चतुर्थी तत्पुरुषः। किन्तु सामान्य षष्ठी इति सूत्रं भविष्यति यदि सम्बन्धदर्शनीय चेत् तत्र सर्वत्रापि षष्ठी तत्पुरुष कॉमन समास वर्तते। पंचमी तत्पुरुष समासस्य कृते मुख्यम् अस्ति भयेन। भयवाचक ये शब्दाः सन्ति तत्र तत्र पंचमी तत्पुरुष समासः भवति। भयार्थिके के शब्दाः तत्र एकं वार्तिकं पठ्यते। भयः, भीतः, भीः, भीतिः, अत्र भय, भीत, भीः, अत्र भीतिरिति इति भवेत्। एकवारं पश्यामि। लघुसिद्धान्तकौमुद्यां न दत्तम्। अस्तु, भयभीति कुत्र गतम्? अत्र एकवारम् अहं सिद्धान्तकौमुदीं पश्यामि, अनन्तरं वदिष्यामि। अस्मिन् विषये साशङ्कं वर्तेऽहम्। किन्तु भय इति शब्देन सह पंचमी तत्पुरुषः भवति। उदाहरणं किं? चोरभयं नाम किं? चोराद्भयं, चोरभयं। वृकभीतिः नाम किं? विग्रहः कथं? वृकात् भीतिः, वृकभीतिः, वृक शैकल, फॉक्स इति अर्थः। व्याघ्रभीतः नाम किं? व्याघ्रात् भीतः, व्याघ्रभीत। वृश्चिकभीः इत्यस्य अर्थः वृश्चिकात् भीः, भीतिः इत्यर्थः। भीः इत्यस्यापि भीतिः, फियर इति अर्थः भवति, फ्राइटन। चोररक्षितः, वस्तुतः रक्षितः। हाँ, अधुना भय इति शब्दः यथा अस्माभिः कारकप्रकरणे दृष्टं। मित्रार्थानां भयहेतुः इति सूत्रम् अधीतं खलु, अत्रापि तदेव प्रयुज्यते। यस्माद् भीतिः भवति तस्य पंचमी, अथवा यः भयहेतुः भवति तस्य पंचमी। यः रक्षति, यस्मात् रक्षति तस्य पंचमी कुर्मः खलु। आरक्षकः चोरात्
जनान् रक्षति, चोरात् रक्षति चोररक्षितः, अत्र चोरात् रक्षितः चोररक्षितः इति वदामः। एषः मनुष्यः चोरात् रक्षितः इति वाक्यं। समस्तपदं कुर्वं चेत् अयं मनुष्यः चोररक्षितः अस्ति, नाम चोर से इसको बचाया गया है। सिंहत्रातः त्रायते नाम रक्षति इत्यस्मिन् अर्थे। सिंहात् त्रातः सिंहात् रक्षितः इत्यस्य अर्थः सिंहत्रातः सिंह रक्षितः इति एव। राज्यनिर्गतः अपादाने पंचमी, separation happens, then we have to use panchami, right? So राज्यात् गतः, राज्यगतः, सॉरी निर्गतः, राज्यनिर्गतः इति वदामः। राज्यं गतः इति द्वितीय तत्पुरुष, गतशब्देन सह द्वितीय, निर्गत इति शब्देन सह पंचमी। अग्रिमं सूत्रमस्ति अपेतापोढमुक्तपतित पतितापत्रस्तैरल्पशः। एतैः शब्दैः सह अपि पंचमी तत्पुरुषो भवति। अपेतः फ्री फ्रॉम, सुखापेतः फ्री फ्रॉम सुखम। अपोढः कल्पनापोढः मीन्स व्हाट? कल्पनायाः अपोढः, वन हु इज टेकन थ्रू कंपना और बाय कंपना। मुक्तः चक्रात् मुक्तः चक्रमुक्तः, अश्वात् पतितः अश्वपतितः, तरंगात् अपत्रस्तः इति तरंगापत्रस्तः इति। षष्ठी तथा सप्तमी अपि अत्रैव समापयामः। What that, can you go back to the previous slide? What does chakra muktaha mean? One who is free from that chakram, either samsara chakram we can take, or Vishnu, what, Sudarshan chakra, etc. Whatever chakram, cycle, free from the cycle of janma and mrityu. Chakra muktah नाम मुक्त महात्मा भक्तः इत्यादिकं कर्तुं शक्यते। तरंग लास्ट वर्ड, इसका क्या मतलब है? इसका इसके पहले हाँ वन हु इज ऑफ वेव्स एक्सेट्रा। ओके। So, Avinashi, why have you given the example of Bhaya here? Because you could use any emotion, right? It could be moha, it could be krodha, and same examples would apply, है ना? These are शास्त्रीय उदाहरणम, whatever they have given, I just put here. That's how. नहीं तो हम बना सकते बहुत सारे मोह मुक्तः. Right. Like putra moha, stri moha, something. And so you could have same kind of examples. Acha, ठीक है, thank you. These are there already, so I didn't put others. So while practicing those sutras, we will use various examples. Now moving on to Shashti and Saptami, I will just cover. Shashti, there is only sutram Shashti. This one is sutram. So whenever Shashti Arthaka, whatever is the meaning of Shashti Vibhakti, means connection if you want to show, that time we can use Shashti Tatpurush Samasah. Rajnyah Purushah Rajapurushah. शिवस्य भक्तः शिवभक्तः, देवस्य आलयः देवालयः, मद्रस्य राजा मद्रराजः, अर्थस्य गौरवम् अर्थगौरवम्, कृष्णस्य सखा कृष्णसखः, भुवः भर्ता भूभर्ता। मद्रराजः कृष्णसखः, अत्र केचन अन्य नियमाः तत्र अहम् अनन्तरं वदिष्यामि। अत्र सप्तमी इति कुर्मः। सप्तमी तत्पुरुष समासः अन्तिमः अस्य मुख्यत्वेन स्मर्तव्यम्। सप्तमी शौण्डैः इति एकं सूत्रम्। शौण्ड इत्यस्य अर्थः भवति वन हु इज स्किल्ड, वन हु इज मास्टर, दैट इज कॉल्ड शौण्डः। तस्मिन्नेव अर्थे केचन शब्दाः उपयुज्यन्ते। शौण्डः, अधि, धूर्तः, कितवः, प्रवीणः, पंडितः,
कुशलः, निपुणः, चपलः, सिद्धः, शुष्क, पक्व, बन्ध एते शब्दाः सन्ति। यदि उत्तरपदे एते शब्दाः भवन्ति एतेषु कश्चन चेत् सः सप्तमी तत्पुरुषसमासो भवति इति अर्थः। एकमेकम् उदाहरणं पश्यामः। निमेषमेकं किञ्चित् अन्तरं स्थापयामि। अक्षशौण्डः, अक्ष इत्यस्य अर्थः भवति डाइस्। अक्षशौण्डः, अक्षेषु शौण्डः, अक्षशौण्डः, स्केल इन डाइसेस। ईश्वरे अधि, ईश्वराधीनः यदि वदामः, ईश्वरस्य अधीनः इति कदाचित् वदन्ति, किन्तु ईश्वरे अधि ईश्वराधीनः, ईश्वरे अधीनः ईश्वराधीनः। अक्षेषु धूर्तः, अक्षधूर्तः, कनिंग इन डाइस इज कॉल्ड अक्षधूर्तः। शकुनी इत्यादिकम्। अथवा अक्षकितवः नाम किं? गेमस्टर इन डाइस। शकुनी इज फेमस एग्जाम्पल। इन द सिमिलर वे वीणायाम् अथवा वीणावादने प्रवीणः वीणा प्रवीणः। वेदे पंडितः अथवा वेदेषु पंडितः वेद पंडितः। काव्येषु कुशलः काव्यकुशलः। शास्त्रेषु निपुणः शास्त्रनिपुणः। कार्ये चपलः कार्यचपलः। काशी क्षेत्रे अथवा काश्यां सिद्धः, one who is prepared in that, prepared in the sense one who learned in that place, काशी सिद्धः ब्राह्मणः। आतप शुष्कः, आतपे शुष्कः आतप शुष्कः। आतप शुष्कः वृक्षः अथवा वस्त्रम् आतप शुष्कम् इत्यादिकं वक्तुं शक्यते। स्थाल्यां पक्वः स्थालीपक्वः, that which is cooked in sthali, sthali in the sense patra। चक्रे बन्धः चक्रबन्धः। These are some examples. So here actually I just introduce 7 sutras in short. So in next class we will be learning in process how it happens. रूप सिद्धिं साक्षात् कुर्मः सूत्रैः सहितम्। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांति। हरि ओम श्री गुरु हरि ओम।